श्री सुक्त 16 हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कांसुस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चंद्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मे नेमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां गुरुणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराष्टेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासाम्नां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिशिनीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् अपहस्त्रजन्तु स्निग्धानि चिक्लितवसमे गृहे नीचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां यः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासोश्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कांसुस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मे नेमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराष्टेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासाम्नां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिशिनीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपहस्त्रजन्तु स्निग्धानि चिक्लितवसमे गृहे नीचदेवीं मातरं श्रियं वासय मे कुले आर्द्रा यः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासोश्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कांसुस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराष्टस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासाम्नां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिशिनीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः शयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् अपहस्त्रजन्तु स्निग्धानि चिक्लितवसमे गृहे नीचदेवी मातरं श्रियं वासय मे कुले आर्द्रा यः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं
चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासोश्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत। हरि ओम हिरण्यवर्णाभरणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यामस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवये श्रेमा देवी जुषतां कांसुस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नशतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराष्टेऽस्मिन् कीर्तिमृत्युं ददातु मे क्षुत्पिपासाम्नां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः शयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयमे कुले मातरं पद्ममालिनीम् अपहस्रजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीच देवीं मातरं श्रियं वासयमे कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासोश्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत। हरि ओम हिरण्यवर्णाभरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यामस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कांसुस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नशतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराष्टेऽस्मिन् कीर्तिमृत्युं ददातु मे क्षुत्पिपासाम्नां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः शयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयमे कुले मातरं पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिक्लितवसमे गृहे नीच देवीं मातरं श्रियं वासयमे कुले आर्द्रा यः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासोश्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकाम सततं जपेत। हरि ओम हिरण्यवर्णाभरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कांसुस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नशतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त रायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराष्टेऽस्मिन् कीर्तिमृत्युं ददातु मे क्षुत्पिपासाम्नां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः शयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयमे कुले मातरं पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिक्लितवसमे गृहे नीच देवीं मातरं श्रियं वासयमे कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासोश्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत। हरि ओम हिरण्यवर्णाभरणीं सुवर्णरजतस्रजां
चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथ मध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कांसोस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चंद्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराष्टेऽस्मिन् कीर्तिमृत्युं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अबुधिं समृद्धिं च सर्वा निर्णोदमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां कर्षिणीं ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः शयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयमि कुले मातरं पद्ममालिनीम् अपः सृजन्तु स्निग्धानि चिक्लित वसमि गृहे निजदेवी मातरं श्रियं वासयमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासोश्वान विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाच्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कांसोस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नशतां त्वां वृणे आदित्यवर्णे तपसो धीजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराष्टेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासाम्नां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अपुतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीशयतामेषः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयमि कुले मातरं पद्ममालिनीम् अपः सृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेवीं मातरं श्रियं वासयमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासुश्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाच्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कांसोस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नशतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतो स्मिराष्टेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासाम्नां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोदे मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां कर्षिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः शयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयमि कुले मातरं पद्ममालिनीम् अपः सृजन्तु स्निग्धानि चिक्लितवसमि गृहे नीचदेवीं मातरं श्रियं वासयमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासोश्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाच्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कांसुस्मिता हिरण्यप्राकारां आर्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नशतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः
उपैतुमां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासाम्नां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोदे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्यिनीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसा काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीशयतामेषः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयमि कुले मातरं पद्ममालिनीम् अपः स्रजन्तु स्निग्धानि चिक्लितवसमि गृहे नीचदेवी मातरं श्रियं वासयमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमुदगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासश्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाच्यमन्वहं सुप्तं पञ्चदशर्चं च श्रीकाम सततं जपेत हरि ओं हिरण्यवर्णामरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वावृथ मध्यां हस्तिनाथ प्रबोधिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जोषतां कांसुस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपदे अलक्ष्मीर्मे नशतां त्वां वृणे आदित्यवर्णे तपसोदिजातो वनस्पतिस्तव वृक्षोतो बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तराय च बाह्या अलक्ष्मीः उपैतुमां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासाम्नां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् स अभूतिं समृद्धिं च सर्वान् निर्णोदय मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्यिनीम् ईश्वरीं सर्वभूतानां तामिहोपहवैश्रियं च मनसः काममाकुतिं वाच्यः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीशयतामेषः कर्दमेन प्रजाभूता मयि सम्भव कर्दव श्रियं वासवे कुले मातरं पद्ममालिनीम् अपः स्रजन्तु स्निग्धानि चिक्लितवसमि गृहे नीचदेवी मातरं श्रियं वासयमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासश्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाच्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथ मध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जोषतां कांसुस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपदे अलक्ष्मीर्मे नशतां त्वां वृणे आदित्यवर्णे तपसोदिजातो वनस्पतिस्तव वृक्षोतो बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त रायाश्च बाह्या अलक्ष्मीः उपैतुमां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासाम्नां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोदय मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्यिनीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रेयं वासयमि कुले मातरं पद्ममालिनीम् अपः स्रजन्तु स्निग्धानि चिक्लितवसमि गृहे नीचदेवी मातरं श्रियं वासयमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासश्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाच्यमन्वहं सुप्तं पञ्चदशर्चं च श्रीकामः सततं जपेत हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभु विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथ मध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कांसुस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपदे अलक्ष्मीर्मे नशतां त्वां वृणे आदित्यवर्णे तपसुदिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासाम्नां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोदय मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्यिनीम् ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य
मयी श्री शयतामिषा कर्दमेन प्रजाभूता मयी संभव कर्दम श्रियं वासयिमे कुले मातरं पद्मवानिनीम् आपः स्रजन्तो स्निग्धानि चिक्लितवस्मि गृहे नीचदेवी मातरं श्रियं वासयिमे कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्मवानिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमल्पगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासो श्वान विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकाम सततं जपेत् हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कांसस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपदे अलक्ष्मीमें नशतां त्वां वृणे आदित्यवर्णे तपसुधि जातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी उपैतुमां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराष्टेऽस्मिन् कीर्तिमृत्युं ददातु मे क्षुत्पिपासाम्नां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां ताम्योपहवये श्रियं मनसः काममाकुतिं वाच सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः शयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रेयं वासयिमि कुले मातरं पद्मवानिनीं वापः सृजन्तु स्निग्धानि चिक्लितवसमि गृहे नीचदेवी मातरं श्रियं वासयिमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेमवानिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्मवानिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासो श्वान विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कांसस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपते अलक्ष्मीमें नशतां त्वां वृणे आदित्यवर्णे तपसुधि जातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराष्टेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासाम्नां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्री शयतां यशा कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयिमि कुले मातरं पद्मवानिनीम् आपः स्रजन्तु स्निग्धानि चिक्लितवसमि गृहे नीचदेवीं मातरं श्रियं वासयिमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्मवानिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासो श्वान विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कांसस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोधि जातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराष्टेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासाम्नां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः शयतामिषा कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयिमि कुले मातरं पद्मवानिनीम् आपः स्रजन्तु स्निग्धानि चिक्लितवसमि गृहे नीचदेवीं मातरं श्रियं वासयिमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं
यस्यां हिरण्यं प्रभुतं गावो दासु श्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुप्तं पञ्चदशर्चं च श्रीकामः सततं जपेत। फलश्रुती पद्मानने पद्मऊरु पद्माक्षी पद्मसंभवे तन्मे भजसी पद्माक्षी येन सौख्यमलभाम्यहम् अश्वदायै गोदायै धनदायै महाधने धनं मे लभतां देवी सर्वकामाश्च देहि मे। पद्मानने पद्मवी पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्ममयी सन्निधत्स्व। पुत्रं पौत्रं धनं धान्यं हस्तश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे। वैनतेय सोमं पीबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यैम ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत। सरसी च नीलये सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करिप्रसिद्ध मह्यमहा विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रीवर्चस्वमायुष्यमारोग्यमाविधात् शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम्।